बेङ्गलूरु मध्ये टर्मिनल् 2 इति इत्युक्ते विमानपत्तनस्य टर्मिनल् 2 इति स्थानतः कानिचन दृश्यानि पश्यतु भवन्तः। अत्र 23-द्विसहस्रतमस्य वर्षस्य जनवरी मासस्य 15 दिनाङ्के एव एतस्य विमानपत्तनस्य टर्मिनल् लोकार्पणं प्रधानमन्त्रिणा मोदी महोदयेन कृतम्। इदानीम् अहम् अत्र अस्मि। इतः कोलालम्पूरं प्रति गन्तुम् अहम् इदानीम् अत्र एव अस्मि। अत्र सर्वं कर्णाटका गार्डन् सिटी इति कर्णाटकः प्रसिद्धः अस्ति बेङ्गलूरु। अतः सर्वम् अत्र सस्य गार्डन् रूपेण एव अत्र सर्वं तेन गार्डन् रूपेण सर्वम् अत्र कृतम् इति विशेषता अस्ति। बहु सम्यक् रीत्या नेचुरल् लैटिङ्ग् अस्ति। उपरितः पश्यतु, सर्वम् अधिकाधिकं सूर्यप्रकाशकारणेन एव अत्र प्रकाशः अस्ति इति विशिष्टता अपि अस्ति। एर्पोर्ट् विमानपत्तनस्थाने अत्र ड्यूटी फ्री आपणाः सन्ति। बहु सम्यक् रीत्या सर्वम् अत्र सज्जीकृतमस्ति। इदानीं बोर्डिङ्ग् द्वारं प्रति अहं गच्छन् अस्मि। आल् बोर्डिङ्ग् गेट्स् इति अत्र लिखितमस्ति। तत्र अहं गच्छन् अस्मि। मार्गमध्ये आपणाः सर्वं सन्ति एव, सर्वे सन्ति एव। इत्युक्ते तत्र गत्वा यदि वस्तूनि क्रेतुम् इच्छन्ति चेत् जनाः तत्र गत्वा सामग्र्यः क्रेतुं शक्नुवन्ति। इदानीं बोर्डिङ्ग् गेट्स् पर्यन्तं सर्वम् अत्र उपरि अपि पश्यतु, सर्वं नेचुरल् लैटिङ्ग्, प्रकृतितः सूर्यरश्मितः एव सर्वम् अत्र लैटिङ्ग्। इत्युक्ते इल्युमिनेशन् अपि अस्ति आर्टिफिशियल्, किन्तु अधिकाधिकं सूर्यप्रकाशस्य उपयोगः ते कृतवन्तः सन्ति। काष्ठ अंशान् उपयुज्य एव सर्वमत्र निर्मितमस्ति। वुडन् फिनिश् एतादृशं ग्लामरस् एथनिक् लुक् इति। इत्युक्ते बेङ्गलूर् गार्डन् सिटी एव अहं पूर्वम् उक्तवान्। अतः गार्डन् सिटी यथा अस्ति तथा एव सर्वमत्र निर्मितमस्ति। अद्य 25-द्विसहस्रतमस्य वर्षस्य अक्टोबर् मासस्य 18 दिनाङ्कः। मम तु कोलालम्पूर् विमानयानमस्ति। इत्युक्ते अत्र द्वितीयपङ्क्तिं पश्यतु, अत्र लिखितमस्ति
1355 कोलालम्पूर् 6C1037। इदानीं तु कन्नडभाषायां लिखितमस्ति, अतः इदानीं तु आङ्ग्लभाषायाम् अस्ति, अतः पठितुं शक्नोमि। पुनः कन्नडभाषायाम् 8C3 मध्ये 6C1037 1355 कोलालम्पूर् इदानीम् आङ्ग्लभाषायाम्। अत्र समयः तु 11:12 C3 इति स्थाने द्वारे अस्ति मम विमानयानम्, अतः तत्र इदानीं गच्छन् अस्मि। अत्र सर्वं पश्यतु, एतादृशं सुन्दररीत्या सर्वम् अत्र एतादृशं सुन्दररीत्या एव अत्र निर्मितमस्ति। गार्डन् सिटी इति यदा ते सङ्कल्पं कृतवन्तः, एतादृशमेव पूर्णं सर्वं काष्ठ अंशान् उपयुज्य एव निर्मितं, कम्प्लीट्लि वुडन् फिनिश् एण्ड् डेकोर्